अथ श्रीयोगवासिष्ठे उत्पत्तिप्रकरणे षट्षष्टितमः सर्गः। श्रीवसिष्ठोवाच एवमेकं परं वस्तु रामनानात्वमेत्यलं नानात्वमिव सञ्जातं दीपाद्दीपशतं यथा भूतमसद्रूपमात्मानं यदि पश्यति विचार्यतेऽन्तस्तदनु भावहीनं न शोचति। चित्तमात्रं नरस्तस्मिन् गते शान्तमिदं जगत् उपानद्गूढपादस्य ननु चर्मास्त्रितैव भूः। पत्रमात्रादृते नान्यत् कदल्या विद्यते यथा भ्रममात्रादृते नान्यज्जगतो विद्यते तथा। जायते बालतामेति यौवनं वार्धकं ततः मृतिं स्वर्गं च नरकं भ्रमाच्चेतो हि नृत्यति। विचित्रबुद्बुदोल्लासे स्वात्मनो व्यतिरेकिणी यथा सुरायाः सामर्थ्यं तथा चित्तस्य संश्रितौ। यथा द्वित्वं शशाङ्कादौ पश्यत्यक्षिमलाबिलं चिच्चैतनकलाक्रान्ता तथैव परमात्मनि। यथा मदवशाद्भ्रान्तान् क्षीवः पश्यति पादपान् तथा चेतनविक्षुब्धान् संसारांश्चित् प्रपश्यति। यथा लीलाभ्रमाद् बालाः कुम्भकृच्चक्रवज्जगत् भ्रान्तं पश्यति चित्तात्तु विद्धि दृश्यं तथैव हि। यदा चिच्चेतति द्वित्वं तदा द्वैतैक्यविभ्रमः यदा न चेतति द्वैतं तदा द्वैतैक्ययोः क्षयः। यच्चेत्यते तदितरद्व्यतिरिक्तं चितोऽस्ति न किञ्चिन्नास्तीति संशान्त्या चितः शाम्यति चेतनम्। चिद्घनेनैकतामेत्य यदा तिष्ठति निश्चलः शाम्यन् व्यवहरन् वापि तदा संशान्त उच्यते। तन्वी चेतयते चेत्यं घनाचिन्नाङ्गचेतति अल्पक्षीवः क्षोभमेति घनक्षीवो हि शाम्यति। चिद्घनैकप्रपातस्य रूढस्य परमे पदे नैरात्मशून्यवेद्याद्यैः पर्यायैः कथनं भवेत्। चिच्चेतनेन चेत्यत्वमेत्येवं पश्यति भ्रमं जातो जीवामि पश्यामि संसरामीत्यसन्मयम्। स्वभावाद्व्यतिरिक्तं तु न चित्तस्यास्ति चेतनं स्पन्दादृते यथा वायोरन्तः किं नाम चेत्यते। चेत्यत्वं सम्भवत्येवं किञ्चिद्यच्चेत्यते चिता रज्जुसर्पभ्रमाभासं तमविद्याभ्रमं विदुः। संविन्मात्रचिकित्स्येऽस्मिन् व्याधौ संसारनामनि चित्तमात्रपरिस्पन्दे संरम्भो न च किञ्चन। यदि सर्वं परित्यज्य तिष्ठस्युत्क्रान्तवासनः अमुनैव निमेषेण तन्मुक्तोऽसि न संशयः। यथा रज्ज्वाम्भुजङ्गाभा विनश्यत्येव वीक्षणात् संविन्मात्रविवर्तेन नश्यत्येव हि संश्रितिः। यत्राभिलाषस्तन्नूनं
सन्त्यज्य स्थीयते यदि प्राप्त एवाङ्गतन्मोक्षः किमेतावति दुष्करम् अपि प्राणांस्तृणमिव जयन्तीह महाशयाः यत्राभिलाषस्तन्मात्रत्यागे कृपणता कथम् यत्राभिलाषस्तत्यक्त्वा चेतसा निरवग्रहम् प्राप्तं कर्मेन्द्रियैर्गृह्णन् त्यजन्नष्टं च तिष्ठ भोः यथा करतले बिल्वं यथा वा पर्वतः पुरः प्रत्यक्षमेव तस्यालमजत्वं परमात्मनः आत्मैव भाति जगद्युदितस्तरङ्गैः कल्पान्त एक इव वारिधिरप्रमेयः ज्ञातः स एव हि ददाति विमोक्षसिद्धिम् त्वज्ञात एव मनसे चिरबन्धनाय। इत्यार्षे श्रीवासिष्ठमहारामायणे वाल्मीकीये उत्पत्तिप्रकरणे लीलोपाख्याने संश्रुतिपरमयोगो नाम षट्षष्टितमः सर्गः। अथ सप्तषष्टितमः सर्गः। श्रीराम उवाच मनस्त्वयोग्यो जीवोऽयं को भवेत् परमात्मनः कथं वास्मिन् समुत्पन्नः को वायं वद मे पुनः। श्रीवसिष्ठो उवाच समस्तशक्तिखचितं ब्रह्म सर्वेश्वरं सदा ययैव शक्त्या स्फुरति प्राप्तां तामेव पश्यति स्वयं यां वेत्ति सर्वात्मा चिरं चेतनरूपिणीं सा प्रोक्ता जीवशब्देन सैव संकल्पकारिणी स्वभावात् कारणं द्वित्वं पूर्वसंकल्पचित् स्वयं नानाकारणतां पश्चाद्याति जन्मामृतिस्थितेः। श्रीराम उवाच एवं स्थिते मुनिश्रेष्ठ दैवं नाम किमुच्यते किमुच्यते तथा कर्म कारणं च किमुच्यते। श्रीवसिष्ठ उवाच स्पन्दात् स्पन्दस्वभावं हि चिन्मात्रमिह विद्यते खेवात इव तत्स्पन्दात् सोल्लासं शान्तमन्यथा चित्वं चित्तं भावितं सत्स्पन्द इत्युच्यते बुधैः दृश्यत्वभावितं चैतद् अस्पन्दनमिति स्मृतम् स्पन्दात् स्फुरति चित्सर्गो निस्पन्दात् ब्रह्म शाश्वतम् जीवकारणकर्माद्या चित्स्पन्दस्याभिधा स्मृता य एवानुभवात्मायं चित्स्पन्दोऽस्ति स एव हि जीवकारणकर्माख्यो बीजमेतद्धि संश्रितेः कृतद्वित्वचिदाभासवशाद्देहमुपस्थितं संकल्पाद्विविधार्थत्वं चित्स्पन्दो याति सृष्टिषु नानाकारणतां यातश्चित्स्पन्दो मुच्यते चिरात् कश्चिज्जन्मसहस्रेण कश्चिदेकेन जन्मना स्वभावात् कारणाद्वित्वं चित्समेत्याधिगच्छति स्वर्गापवर्गनरकबन्धकारणतां शनैः हेम्नीव कटकादित्वं काष्ठलोष्टसमस्थितौ देहे तिष्ठति नानात्वं जडे भावविकारजम्
अजातमप्यसद्रूपं पश्यतीदं मनोभ्रमः जातः स्थितो मृतोऽस्मीति भ्रमार्तः पत्तनं यथा अहं ममेत्यसद्रूपमेव चेतः प्रपश्यति अदृष्टपरमार्थत्वा दाशाविवशसंस्थिति मथुराधिपतेराज्ञो यथाश्वपच सम्भ्रमः आसीदेवं हि चित्तस्य स्फुरतीयं जगत्स्थितिः सर्वमेव मनोमात्र भ्रान्त्युल्लास विजृम्भणम् इदं जगत्तया राम प्रस्फुरत्यम्बुभङ्गवत् शिवात् प्राक्कारणात् पूर्वं चिच्चेत्यकलनोन्मुखी उदेति सौम्याज्जलधेः पयः स्पन्दो मनागिव स्फुरणाज्जीवचक्रत्व मेति चित्तोर्मितां दधत् चिद्बारि ब्रह्मजलधौ कुरुते सर्गबुद्बुदान् स्वस्थः सौम्य समस्यैतद् यत्सिंहस्य विजृम्भणम् ब्रह्मणः संविदाभासस्तत्सञ्चेत्यमिव स्वयम् चित्संवित्योच्यते जीवः संकल्पात् स मनो भवेत् बुद्धिश्चित्तमहङ्कारो मायेत्याद्यभिदं ततः तन्मात्रकल्पनापूर्वं तनोतीदं जगन्मनः असत्यं सत्यसङ्काशं गन्धर्वनगरं यथा शून्ये दृशः स्फारान्मुक्तावल्यादिदर्शनम् यथा स्वप्ने भ्रमश्चैव तथा चित्तस्य संश्रितिः शुद्ध आत्मा नित्यतृप्त इव शान्तः समस्थितः अपश्यन् पश्यति वेमं चित्ताख्यं स्वप्नविभ्रमम् संश्रुतिर्जाग्रदित्युक्तं स्वप्नं विदुरहङ्कृतिं चित्तं सुषुप्तभावस्याच्चिन्मात्रं तुर्यमुच्यते अत्यन्तशुद्धे सन्मात्रे परिणामनिरामयं तुर्यातीतं पदं तत्स्यात् तस्थो भूयो न शोचति तस्मिन् सर्वमुदेतीदं तस्मिन्नेव प्रलीयते न चेदं न च तत्रेदं दृष्टौ मुक्तावली यथा अरोधकत्वात् खं हेतुर्यथा वृक्षसमुन्नतेः अकर्तापि तथा कर्ता चेतनाब्धिर्जगत्स्थितेः सन्निधानाद्यथा लौहः प्रतिबिम्बस्य हेतुताम् यात्यादर्शस्तथैवायं चिन्मयोऽप्यर्थवेदने बीजमङ्कुरपत्रादि युक्त्या यद्वत् फलं भवेत् चिन्मात्रं चित्तजीवादियुक्त्या तद्वन्मनो भवेत् स्वतो बीजफला विप्रुड् यथा बीजं पुनर्भवेत् तथा चिच्चेत्यचित्तादि त्यक्त्वा स्वस्थान तिष्ठति यद्यप्यबोधे बोधे वा बीजान्तस्तरुबीजयोः इयान् भेदोऽस्ति न जगद् ब्रह्मणोरपि चित्तयोः तथापि व्यज्यते बोधे सत्यात्मकमखण्डितम् रूपश्रीरिव दीपेन चिन्मात्रालोकरूपी यत् यद्यन्निखन्यते भूमेर्यथा तत्तन्नभो भवेत्
या विचार्यते विद्या तथा सा परं भवेत्। स्फटिकान्तः सन्निवेशः स्थाणुता वेदनाद्यथा शुद्धेनानापि नानेव तथा ब्रह्मोदरे जगत्। ब्रह्म सर्वं जगद्वस्तु पिण्डमेकमखण्डितम् फलपत्रलता गुल्म पीठबीजमिव स्थितम्। श्रीराम उवाच अहो चित्रं जगदिदमसत्सदिव भासते। अहो बृहदहो स्वस्थमहो स्फुटमहो तनु। ब्रह्मणि प्रतिभासात्मा तन्मात्रगुणगोलकः अवश्यायकणाभासो यथा स्फुरति तच्छ्रुतम्। यथासौ याति वैपुल्यं यथा भवति चात्मभूः यथा स्वभावसिद्धार्थात् तथा कथय मे प्रभो। श्रीवसिष्ठ उवाच अत्यन्तासम्भवद्रूपमनन्यत् स्वस्वभावतः अत्यन्ताननुभूतं सत् स्वानुभूतमिवाग्रतः। उल्लासफुल्लोफुल्लाङ्ग इति बालहृदि स्फुटं यथोदेति तथोदेति परे ब्रह्मणि जीवता। मानमेयात्मिका शुद्धा सत्यैवा सत्यवत्स्थिता भिन्नेव च न भिन्ना स्याद् ब्रह्मणो ब्रह्मणात्मिका। यथा ब्रह्म भवत्याशु जीवः कलनजीवितः यथा जीवो भवत्याशु मनो मननवेदनात्। चित्तं तन्मात्रमननं पश्यत्याशु स्वरूपवत् एष सद्यो निललवप्रख्यः स्फुरति खान्तरे। अस्तनिमेषोऽनुभवत्यवश्यायकणोपमं संवेदनात्मकं कालकलितं कान्तमात्मनि। अहं किमिति शब्दार्थ वेदनाभोगसंविदं संविदं तत्त्वशब्दार्थं जीवः पश्यति सार्थकम्। तादृक्ष सोऽथ रसशब्दार्थवेदनं भाविजिह्वार्थनाम्नैकदेशेऽनुभवति क्षणात्। तादृक्षवेदनात्तेजः शब्दार्थोन्मुखतां गतः भविष्यन्नेत्रनाम्नैकदेशे भवति भासनम्। तादृक्षवेदनात् सोऽथ घ्राणं तद्दृष्टिवेदनात् स्थितो यस्मिन् भवतीति तावद्दृश्यादिता स्थिता। एवं प्रायः स जीवात्मा काकतालीयवच्छनैः विशिष्टसन्निवेशत्वं भावितं पश्यति स्वतः। स तस्य सन्निवेशस्य त्वसतोऽपि सतः सतः शब्दभावैकदेशत्वं श्रवणार्थेन विन्दति। स्पर्शभावैकदेशत्वं त्वक्शब्दार्थेन विन्दति। रसभावैकदेशत्वं रसनात्वेन विन्दति। रूपभावैकदेशत्वं नेत्रार्थाकृति पश्यति। गन्धभावैकदेशत्वं नासिकात्वेन पश्यति। एवं भावमयैः सत्ता प्रकटीकरणक्षमं भविष्यदिन्द्रियाख्यं स रन्ध्रं पश्यति देहके।
इत्येवमादिजीवस्य राघवाद्यतनस्य च उदेति प्रतिभासात्मा देह एवातिवाहिकः अनाख्येयं परासत्ता स्यातिवाहिकतामिव सा गच्छत्यपगच्छन्ति तादृक् सत्यात्मभावनात् मातृमेयप्रमाणादि यदा ब्रह्मैव वेदनात् तदातिवाहिकोक्तीनां कः प्रसङ्गस्तदेव तत् अन्यत्ववेदनादन्यः परस्मादातिवाहिकः ब्रह्मत्ववेदनाद् ब्रह्म सा संवित्तिर्हि नान्यजा। श्रीराम उवाच असम्भवादसंवित्तेर्ब्रह्मात्मैकतयाथवा को मोक्षः को विचारश्चेत्यलं भेदविकल्पनैः। श्रीवसिष्ठ उवाच सिद्धान्तकाल एवैष प्रश्नस्ते रामराजते अकालपुष्पमाला हि शोभनापि न शोभते सार्थैवानर्थिका कालमाला विलसिता यथा तथैवाकालमिज्जन्तौ सर्वं काले हि शोभते प्रतिबन्धाभ्यनुज्ञानां कालो दातेति दृश्यते ननु सर्वपदार्थानां कालेन फलयो गतः एवमेव स जीवात्मा स्वप्नात्मा समुपस्थितः पितामहत्वमुच्छूनं पश्यन्नात्मनि कालतः ओमुच्चारणसंवित्ति वेदनाच्च प्रपश्यति यत्करोति मनोराज्यं भवत्याशु स तन्मयः इदमेवमसत्सर्वमिव व्योम्नि ततात्मनि पर्वतोच्चाकृतिर्व्योम जगद्व्योम्नि विजृम्भते नेह प्रजायते किञ्चिन्नेह किञ्चिद्विनश्यति जगद्गन्धर्वनगररूपेण ब्रह्म जृम्भते यथैव पद्मजादीनां जीवानां सदसन्मयी सत्ता तथैव सर्वेषा मा सरीसृपमासुरम् संवित् सम्भ्रम एवाय मेवमभ्युत्थितोऽप्यसन् आब्रह्मकीटसंवित्तेः सम्यक् संवेदनात् क्षयः यथा सम्पद्यते ब्रह्मा कीटः सम्पद्यते तथा कीटस्तु रूढभूतौघ बलनात् तुच्छकर्मकः यदेव जीवनं जीवे चेत्योन्मुखचिदात्मकं तदेव पौरुषं तस्मिन् सारं कर्म तदेव च ब्रह्मणः सुकृतात् पापात् कीटकस्य समुत्थितेः चित्तन्मात्रात्मिका भ्रान्तिः प्रेक्षामात्रं भवेत् क्षयः मातृमानप्रमेयाणि न चिन्मात्रेतरद्यतः ततो द्वैतैक्यवादार्थः शशशृङ्गाज्जिनीसमः भावदार्ढ्यात्मकं मिथ्या ब्रह्मानन्दो विभाव्यते आत्मैव कोशकारेण लालादार्ढ्यात्मकं यथा मनसा ब्रह्मणा यद्यथा दृष्टं विभावितं तत्तथा दृश्यते तज्ज्ञैः स्वभावस्यैव निश्चयः यथा यदुदितं वस्तु
तत्तन्न विना भवेत् निमेषमपि कल्पं वा स्वभावस्यैष निश्चयः अलीकमिदमुत्पन्नमलीकं च विवर्धते अलीकमेव स्वदते तथालीकं विलीयते शुद्धं सर्वगतं ब्रह्मानन्तमद्वितीयं दुःखबोधवशादशुद्धमिवासदिवानेकमिवा सर्वगमिवावबुध्यते जलमन्यत्तरङ्गोऽन्य इति बालकुकल्पनया भेदः कल्प्यत एवम् अवास्तवस्तस्माद्यो योऽयमाभाति भेदः स केवलमतत्वविद्भिः परिकल्पितो रज्ज्वां सर्प इव एवं भेदाभेदशक्त्यो ररिमित्रयोरेव ब्रह्मण्येव सम्भवेत् तेनात्मना द्वितीयेनैव द्वित्वमिवाततं यथा सलिलेन तरङ्गकल्पनया सुवर्णेन कटककल्पनयैवमिति अतस्तेन स्वयमेवात्मनात्मान्य इव चेत्यते अतः कलना जाता सैव स्फारतां प्राप्य मनः सम्पन्नं तेनाहं भावः कल्पितो निर्विकल्प प्रत्यक्षरूपमेतत् प्रथमं तन्मनस्तदहं भवति क्षिप्रमहं शब्दार्थभावनात् ततो मनोऽहङ्काराभ्यां स्मृतिरनुसंहिता तैस्त्रिभिस्तदनुभूत तन्मात्राणि कल्पितानि तन्मात्रेषु जीवेन चित्तात्मना स्वयं काकतालीयवद् ब्रह्मोपादानादि यान् सन्निवेशः कल्पितो दृश्यते एवं यदेव मनः कल्पयति तदेव पश्यति सद्वा भवत्वसद्वा चित्तं यत्कल्पयत्यभिनिविष्टं तत्तत्पश्यति यास्यति सदिव प्रतिभासमुपगतं सद्यः इत्यार्षे श्रीवासिष्ठमहारामायणे वाल्मीकीये मोक्षोपाये उत्पत्तिप्रकरणे सत्योपदेशो नाम सप्तषष्टितमः सर्गः अथ अष्टषष्टितमः सर्गः श्रीवसिष्ठोवाच अत्रैवोदाहरन्तीमामितिहासं पुरातनं राक्षस्योक्तं महाप्रश्न जालमावलिताखिलम् अस्ति कज्जलपङ्काद्रेरिवोग्राशालभञ्जिका हिमाद्रेरुत्तरे पार्श्वे कर्कटी नाम राक्षसी विशूचिकाभिधाना च नाम्नाप्यन्यायबाधिका विन्ध्याटवीव देहेन शुष्काकार्ष्यमुपागता महाबलाग्निनयना रोदोरन्ध्रार्धपूरणी नीलाम्बरधरा कृष्णा देहबद्धेव यामिनी नीहारवसनच्छन्ना मेदुराभ्रशिरःपटा लम्बाभ्रबिम्बोल्लसिता नित्योत्थितिमिरोर्ध्वजा स्थिरविद्युल्लता नेत्रा तमालतरुजानुका वैदूर्यशूर्पाग्रनखी भस्मनीहारहासिनी निर्मांसनरदेहौघ पुष्पश्रग्दामभूषिता सर्वाङ्गोदात्तसम्प्रोत शबमाला विराजिता बेतालवेषविचलत् कालकङ्कालकुण्डला अर्कादानोत्कदीर्घाग्र
भीमोग्रभुजमण्डला तस्या विपुलकायत्वाद्दुर्लभत्वान्निजान्धसः अतृप्तोर्णबलेखाया इवाभूज्जाठरो नलः न कदाचन सा तृप्तिमुपयाता महोदरी बडवानलजिह्वेव चिन्तयामास चैकदा जम्बूद्वीपगतान् सर्वान् निगिरामि जनान् यदि अनारतमनुश्वासं जलराशिमिवार्णवः मेघेन मृगतृष्णेव तन्मे क्षुदुपशाम्यते अविरुद्धैव सा युक्तिर्यया पदिः जीव्यते मन्त्रौषधतपोदान देवपूजादिरक्षितं सममेव जनं सर्वं निर्बाधं कः प्रबाधते तपः करोमि परमखिन्नेनैव चेतसा तपसैव महोग्रेण यद्दुरापं तदाप्यते इति संचिन्त्य सा सर्वजन्तुजात जिघांसया तपोर्थमथ सस्मार पर्वतं भूतदुर्गमम् आरुरोह च तच्छृङ्गं स्थिरविद्युद्विलोचना हस्तपादादिमद्देहा श्यामलेवाभ्रमण्डली तत्र गत्वाथ सा स्नात्वा तपः कर्तुं कृतस्थितिः अतिष्ठदेकपादेन चन्द्रार्का स्पन्दलोचना क्रमेण दिवसाः पक्षास्तस्यामासर्तवो ययुः शीतातपेषु लीनायाः कृताया इव शैलतः सा बभूवाभ्रमालायाः समासं स्तम्भिता कृतिः कृष्णोर्ध्व गोर्ध्वकेशी च खमाहर्तु मिवोद्गता आलोक्यतां पवनजर्जरिताङ्गकत्वक् चीराङ्गणाकृतिरणत्पवनावधूतैः ऊर्ध्वस्थमूर्धजतमः पटलैर्दधानां तारौघमौक्तिकमजः समुपाजगाम। इत्यार्षे श्रीवासिष्ठमहारामायणे वाल्मीकीये उत्पत्तिप्रकरणे लीलोपाख्याने राक्षसीवर्णनं नाम 68तमः सर्गः। अथ 69तमः सर्गः। श्रीवसिष्ठोवाच अथ वर्षसहस्रेण तां पितामह आययौ दारुणं हि तपस्सिद्ध्यै विषाग्निरपि शीतलः मनसैव प्रणम्यैनं सा तथैव स्थिता सती कोबरः क्षुच्छमायालमिति चिन्तान्विताभवत् आस्मृतं प्रार्थयिष्येऽहं वरमेकमिमं विभुम् अनायसी चायसी च स्यामहं जीवसूचिका अस्योक्त्या द्विविधा सूचिर्भूत्वा लक्ष्या विशाम्यहं प्राणिनां सह सर्वेषां हृदयं सुरभिर्यथा यथाभिमतमेतेन ग्रसेयं सकलं जगत् क्रमेण क्षुद्विनाशाय क्षुद्विनाशः परं सुखम् इति संचिन्तयन्तीं ताम् उवाच कमलालयः अन्यादृश्यास्तथा दृष्ट्वा स्तनिताभ्रारवोपमम् ब्रह्मोवाच पुत्री कर्कटिके रक्षः कुलशैलाभ्रमालिके उत्तिष्ठत्वं तु तुष्टोऽस्मि
गृहाणाभिमतं वरम्। कर्कट्युवाच भगवन् भूतभव्येश स्यामहं जीवसूचिका अनायसी चायसी च विधेर्पयसि चेद्वरम्। श्रीवसिष्ठोवाच एवमस्त्विति तामुक्त्वा पुनराह पितामह सूचिकासोपसर्गा त्वं भविष्यसि विसूचिका। सूक्ष्मया मायया सर्वलोकहिंसां करिष्यसि दुर्भोजना दुरारम्भा मूर्खा दुस्थितयश्च ये। दुर्देशवासिनो दुष्टास्तेषां हिंसा करिष्यसि प्रविश्या हृदयं प्राणैः पद्मप्लीहादिबाधनात्। बातलेखात्मिका व्याधिर्भविष्यसि विसूचिका सगुणं विगुणं चैव जनमासादयिष्यसि। गुणान्वितचिकित्सार्थं मन्त्रोऽयं तु मयोच्यते। ब्रह्मोवाच हिमाद्रेरुत्तरे पार्श्वे कर्कटी नाम राक्षसी विसूचिकाभिधाना सा नाम्नाप्यन्यायबाधिका। तस्या मन्त्रः ॐ ह्रीं ह्रां ह्रीं ह्रां विष्णुशक्तये नमः। ॐ नमो भगवति विष्णुशक्तिमेनां। ॐ हर हर नय नय पच पच मथ मथ उत्सादय दूरे कुरु स्वाहा। हिमवन्तं गच्छ जीव सह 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 चन्द्रमण्डलगतोऽसि स्वाहा। इति मन्त्री महामन्त्रं न्यस्य वामकरोदरे। मार्जयेदातुराकारं तेन हस्तेन संयुतः हिमशैलाभिमुख्येन विद्रुतां तां विचिन्तयेत्। कर्कटीकर्कशाक्रन्दां मन्त्रमुद्गरमर्दिताम् आतुरं चिन्तयेच्चन्द्रे रसायनहृदि स्थितम्। अजरामरणं युक्तं मुक्तं सर्वाधिविभ्रमैः। साधको हि शुचिर्भूत्वा स्वाचान्तः सुसमाहितः क्रमेणानेन सकलां प्रोच्छिनत्ति विसूचिकाम्। इति गगनगतस्त्रिलोकनाथो गगनगसिद्धग्रहीतसिद्धमन्त्रः गत उपगतशक्रबन्द्यमानो निजपुरमक्षयमायमुज्ज्वलश्रीः। इत्यार्षे श्रीवासिष्ठमहारामायणे वाल्मीकीये उत्पत्तिप्रकरणे सूच्युपाख्याने विसूचिकामन्त्रकथनं नाम 59तमः सर्गः।